आतनुष्व प्रतनुष्व उद्धमाधमसन्धमा आदित्ये चन्द्रवर्णानाम् गर्भमाधेहि यः पुमाने इतः सिक्तगुम् सूर्यगतम् चन्द्रमसेरसङ्कृधि वारादञ्जनजाग्रेऽग्निम् य एको रुद्र उच्यते असङ्ख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्त्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्निजे मुरिन्नपाशिनः दधन्वेवता इह मामन्त्रैरिन्द्रहरिभिः यामि मयूररोमभिः मा केचिन्निजे मुरिन्नपाशिनः निधन्वेवताम् इमि अणुभिश्च महद्भिश्च निघृष्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुगे अग्निर्विभ्राष्टिवसनः वायुश्वेतसि कद्रुकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योऽगुम् सुब्रह्मण्योऽगुम् सुब्रह्मण्योम् इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषणश्वस्य मेने गौरावस्कन्दिन्दहल्यायैजार कौशिकब्राह्मणगौतमब्रुवाण अरुणाश्वा इहागताः वसवः पृथिवीक्षितः अष्टौ दिग्वाससोऽग्रजः अग्निश्च जातवेदाश्चेत्येते ताम्राश्वा आस्ताम्ररथाः ताम्रवर्णा आस्तथासिताः दण्डहस्ता आह्खादग्धतः इतो रुद्रा आः पराङ्गताः उक्तग्निस्थानम् प्रमाणम् च पुरहिता बृहस्पतिश्च सविता च विश्वरूपैरिहागताम् रथेनोदकवर्त्मना अप्सुषा इति तद्वयोः उक्तो वेषो वासागुंसि च कालावयवानामितः प्रतीज्य वासात्या इत्यश्विनोः कोऽन्तरिक्षे शब्दम् करोतीति वासिष्ठो रौहिणो मीमागुंसाञ्चक्रे तस्यैषा भवति वाश्रेव विद्युदिति ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमाम् महीम् अहम् वेद न मे मृत्युः न चामृत्युरघाहरत् अष्टयोऽन्यष्टपुत्रम् अष्टपदितमन्तरिक्षम् अहम् वेद न मे मृत्युः न चामृत्युरघाहरत् अष्टयोनीमष्टपुत्राम् अष्टपत्नीममून्दिपम् अहम् वेद न मे मृत्युः न चामृत्युरघाहरत् सुत्रामाणम् महीमूषु अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्च जनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वः परि देवाम् उपप्रैत्सप्तभिः परावार्ताण्डमास्यते सप्तभिः पुत्रैरदितिः
उपप्रैत्पूर्व्यम् युगम् प्रजायै मृत्यवेतत् परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वादिश्चेत्येते हिरण्यगर्भो हगुंसः शुचिषत् ब्रह्मजज्ञानन्ददित्पदमिति गर्भः प्राजापत्यः अथ पुरुषः सप्तपुरुषः योऽसौ तपन्नुदेति स सर्वेषाम् भूतानाम् प्राणानादायोदेति मामे प्रजायामा पशूनाम् मा मम प्राणानादायोदगाः असौ योऽस्तमेति स सर्वेषाम् भूतानाम् प्राणानादायास्तमेति मामे प्रजायामा पशूनाम् मा मम प्राणानादायास्तङ्गाः असौ य आपूर्यति स सर्वेषाम् भूतानाम् प्राणैरापूर्यति मामे प्रजायामा पशूनाम् मा मम प्राणैरापूरिष्ठाः असौ यो पक्षीयते स सर्वेषाम् भूतानाम् प्राणैरपक्षीयते मामे प्रजायामा पशूनाम् मा मम प्राणैरपक्षेष्ठाः अमूनि नक्षत्राणि सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनाम् मा मम प्राणैरपप्रसृपतमोत्सृपत इमे मासाश्चार्धमासाश्च सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनाम् मा मम प्राणैरपप्रसृपतमोत्सृपत इम ऋतवः सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनाम् मा मम प्राणैरपप्रसृपतमोत्सृपत अजगुम् संवत्सरः सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनाम् मा मम प्राणैरपप्रसृपमोत्सृप इदमहः सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनाम् मा मम प्राणैरपप्रसृपमोत्सृप इयगुम् रात्रिः सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनाम् मा मम प्राणैरपप्रसृपमोत्सृप ॐ भूर्भुवः स्वः एतद्वो मिथुनम् मानो मिथुनगुम् रेढ्वम् अथादित्यस्याष्टपुरुषस्य वसूनामादित्यानागस्थाने स्वतेजसा भानि रुद्राणामादित्यानागस्थाने स्वतेजसा भानि आदित्यानामादित्यानागस्थाने स्वतेजसा भानि सतागम् सत्यानाम् आदित्यानागस्थाने स्वतेजसा भानि अभिधून्वतामभिघ्नताम् वातवताम् मरुताम् आदित्यानागस्थाने स्वतेजसा भानि
ऋभूणामादित्यानागस्थाने स्वतेजसा भानि विश्वेषाम् देवानाम् आदित्यानागस्थाने स्वतेजसा भानि संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवस्वः रश्मजो वो मिथुनम् मानो मिथुनगम् रेढ्वम् आरोगस्य स्थाने स्वतेजसा भानि भ्राजस्य स्थाने स्वतेजसा भानि पटरस्य स्थाने स्वतेजसा भानि पतङ्गस्य स्थाने स्वतेजसा भानि स्वर्णरस्य स्थाने स्वतेजसा भानि ज्योतिषीमतस्य स्थाने स्वतेजसा भानि विभासस्य स्थाने स्वतेजसा भानि कश्यपस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवस्वः आपो वो मिथुनम् मानो मिथुनगम् रेढ्वम् अथ वायोरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमानानागम् रुद्राणागस्थाने स्वतेजसा भानि व्यवदातानागम् रुद्राणागस्थाने स्वतेजसा भानि वासुकिवैद्युतानागम् रुद्राणागस्थाने स्वतेजसा भानि रजतानागम् रुद्राणागस्थाने स्वतेजसा भानि परुषाणागम् रुद्राणागस्थाने स्वतेजसा भानि श्यामानागम् रुद्राणागस्थाने स्वतेजसा भानि कपिलानागम् रुद्राणागस्थाने स्वतेजसा भानि अतिलोहितानागम् रुद्राणागस्थाने स्वतेजसा भानि ऊर्ध्वानागम् रुद्राणागस्थाने स्वतेजसा भानि अवपतन्तानागम् रुद्राणागस्थाने स्वतेजसा भानि वैद्युतानागम् रुद्राणागस्थाने स्वतेजसा भानि प्रभ्राजमानीनागम् रुद्राणीनागस्थाने स्वतेजसा भानि व्यवदातीनागम् रुद्राणीनागस्थाने स्वतेजसा भानि वासुकिवैद्युतीनागम् रुद्राणीनागस्थाने स्वतेजसा भानि रजतानागम् रुद्राणीनागस्थाने स्वतेजसा भानि परुषाणागम् रुद्राणीनागस्थाने स्वतेजसा भानि श्यामानागम् रुद्राणीनागस्थाने स्वतेजसा भानि कपिलानागम् रुद्राणीनागस्थाने स्वतेजसा भानि अतिलोहितीनागम् रुद्राणीनागस्थाने स्वतेजसा भानि ऊर्ध्वानागम् रुद्राणीनागस्थाने स्वतेजसा भानि अवपतन्तीनागम् रुद्राणीनागस्थाने स्वतेजसा भानि वैद्युतीनागम् रुद्राणीनागस्थाने स्वतेजसा भानि ॐ भूर्भुवस्वः रूपाणि वो मिथुनम् मानो मिथुनगम् रेढ्वम् अथाग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वतेजसा भानि जातवेदस उपदिश्यस्य स्थाने स्वतेजसा भानि